ओम नमो भगवते वासुदेवाय। दशमोध्याय विभूति योग श्री भगवान वाच भूयो एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकामया न मे विदुषुरो गणाः प्रभवं न महर्षय अमहादीर्देवानां महर्षिणां च सर्वशः यो माम् अजम् अनादिं च वेत्ति लोको महेश्वरम् असंमूढ समर्थेषु सर्वपापैकमुच्यते बुद्धिर्ज्ञानम् असंमोह क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च अभयमेव च अहिंसा समता तुष्टि तपोदानं यशो अजश भवन्ति भावा भूतानां मत्तैव पृथग्विराः महर्षयो सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानुषा जाता येषां लोको इमा प्रजा एतां विभूतिं योगं च ममो यो वेत्ति तत्ततः स्वाभिकम्पेन योगेन युज्यते नात्र संशय अहं सर्वस्य प्रभवो मत् सर्वं प्रवर्तते इति मत्वा भजन्ते मां दूधा भाव समन्वितः मच्चित्ता मद्गतो प्राण बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषामेव अनुकम्पार्थम् अहमज्ञानजं तमः नाशयामात्मभावस्तु ज्ञानदीपेन भास्वता। अर्जुन वाक्य परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयो सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासो स्वयं चैव ब्रवीषिमि सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते भगवान् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं व्यक्त्वं पुरुषोत्तम भूतभावन भूतेषु देव मे देव जगत्पते वक्तुम् अर्हस्य अशेषेण दिव्याध्यात्म विभूतय याभिर्विभूतिभिर्लोकान् इमां स्वं व्यक्तिष्ठसि। कथं विद्यामहं योगिं स्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽसि भगवन् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि छिन्नतो नास्ति नियमृतम्। श्री भगवान वाच हन्तते कथयिष्यामि दिव्याध्यात्म विभूतय प्राधान्यतो कुरु स्वेष्ट नस्तन्त विस्तरस्मि अहम् आत्मा गुणाकेश सर्वभूताशयस्थित अहमादिश्च मध्यं च भूतानमन्त एव च आदित्यानम् अहं विष्णु
ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशि वेदानां समुवेदस्मि दिवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसुनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुखं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्धः सरसामस्मि सागरः महर्षिणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां यपयज्ञोऽस्मि स्थावराणां हिमालय अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथ सिद्धानां कपिलो मुनि उच्चैश्रवशमशानां विद्धि पार्थ माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनुनामस्मि कामधु वरुणस्त्वजनश्चास्मि कन्दर्पो सर्पाणाम् अस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो जगसामहम् पितॄणामर्जमाश्चास्मि यमः संयमताम् अहम् प्रह्लादश्चास्मि दैत्यानां कालकलयतामहम् मृगाणां च मृगेन्द्रियोऽहं वैनतेयश्च पक्षिणां पवनो पवतामस्मि रामशस्त्रभृतामहं रुद्धशानां मकरश्चास्मि सुतसामस्मि जाह्नवी सर्गानामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वाद प्रवदताम् अहम् अक्षराणाम् अकारस्मि गन्धो सामासिकस्य च अहमेवाक्षयो कालो धाताहं विश्वतो मुख मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीर्वाक् च नारीणां श्रुतिर्मेधा धृतिक्षमा बृहत्सामो तथा साम्नां गायत्री छन्दसाम् अहम् मासानां मर्गशिक्षोऽहम् ऋतूनां कुसुमाकरः दूतं छलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि स्वत्तं स्वत्तवतामहम् वृष्णीनां वासुदेवस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यास कवीनामुशना कवि दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवताम् अहम् यच्चापि सर्वभूतानां बीजं तद् अहमर्जुन न तदस्ति विना यत्स्यान् मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप तेषत्तुद्देशतो प्रोक्तो विभूतेर्विस्तरो मया यद् यद् विभूतिमत्सत्तं श्रीमधुरीतमेव वा तत्तदेवावगच्छत्वं ममो तेज अंश संभवम् अथवा बहुनैतेन किञ्जतेन तवार्जुन विष्टभ्या अहमिदं कृष्णम् एकांशेन स्थितो जगत् इति श्री महाभारत शतसहस्रां संहितायां
वैयासिक्यां भीष्म पर्वणि श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमोऽध्याय। ओम यदक्षरं परिभ्रष्टं मात्राहीनं च यद् भवेत् पूर्णं भवति तत्सर्वं तत्प्रसादात् सुरेश्वरः। ओम तत्सत् ओम तत्सत् ओम तत्सत्।